श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे एकषष्टितमः सर्गः। दृष्ट्वाश्रमपदं शून्यं रामो दशरथात्मजः रहितां पर्णशालां च प्रविद्धान्यासनानि च। अदृष्ट्वा तत्र वैदेहीं संनिरीक्ष्य च सर्वशः उवाच रामः प्राकृष्य प्रगृह्य रुचिरौ भुजौ। क्व नु लक्ष्मण वैदेही कं वा देशमितो गता केनाहृता वा सौमित्रे भक्षिता केन वा प्रिया। वृक्षेणावार्य यदि मां सीते हसितुमिच्छसि अलं ते हसितेनाद्य मां भजस्व सुदुःखितम्। यैः सह क्रीडसे सीते विश्वस्तैः मृगपोतकैः एते हीनास्त्वया सौम्ये ध्यायन्त्याश्राविलेक्षणाः। सीतया रहितोऽहं वै न हि जीवामि लक्ष्मण वृतं शोकेन महता सीताहरणजेन माम्। परलोके महाराजः नूनं द्रक्ष्यति मे पिता। कथं प्रतिज्ञां संसृत्य मया त्वमभियोजितः अपूरयित्वा तं कालं मत्सकाशमिहागतः। कामवृत्तमनार्यं मां मृषावादिनमेव च धिक्त्वामिति परे लोके व्यक्तं वक्ष्यति मे पिता। विवशं शोकसन्तप्तं दीनं भग्नमनोरथं मामिहोत्सृज्य करुणं कीर्तिर्नरमिवानृजुम्। क्व गच्छसि वरारोहे मामुत्सृज्य सुमध्यमे त्वया विरहितश्चाहं मोक्ष्ये जीवितमात्मनः। इतीव विलपन् रामः सीतादर्शनलालसः न ददर्श सुदुःखार्तः राघवो जनकात्मजाम्। अनासादयमानं तं सीतां दशरथात्मजं पङ्कमासाद्य विपुलं सीदन्तमिव कुञ्जरम्। लक्ष्मणो राममत्यर्थम् उवाच हितकाम्यया मा विषादं महाबाहो कुरु यत्नं मया सह इदं च हि वनं शूरा बहुकन्दरशोभितम्। प्रियकाननसञ्चारा वनोन्मत्ता च मैथिली सा वनं वा प्रविष्टा स्यात् नളിनीं वा सुपुष्पिताम्। सरितं वापि सम्प्राप्ता मीनवञ्जुलसेवितां स्नातु कामा निलीना स्यात् हासकामा वने क्वचित्। वित्रासयितु कामा वा
लीना स्यात् कानने क्वचित् जिज्ञासमाना वैदेही त्वां मां च पुरुषर्षभा तस्याह्यन्वेषणे श्रीमन् क्षिप्रमेव यतावहै वनं सर्वं विचिनुवः यत्र सा जनकात्मजा मन्यसे यदि काकुत्स्था मा स्म शोके मनः कृथाः एवमुक्तस्तु सौहार्दात् लक्ष्मणेन समाहितः सह सौमित्रिणा रामः विचेतुमुपचक्रमे तौ वनानि गिरींश्चैव सरितश्च सरांसि च निखिलेन विचिन्वानौ सीतां दशरथात्मजौ तस्य शैलस्य सानूनि गुहाश्च शिखराणि च निखिलेन विचिन्वानौ नैव तामभिजग्मतुः विचित्य सर्वतः शैलं रामो लक्ष्मणमब्रवीत् नेह पश्यामि सौमित्रे वैदेहीं पर्वते शुभाम् ततो दुःखाभिसन्तप्तः लक्ष्मणो वाक्यमब्रवीत् विचरन् दण्डकारण्यं भ्रातरं दीप्ततेजसम् प्राप्स्यसि त्वं महाप्राज्ञ मैथिलीं जनकात्मजां यथा विष्णुर्महाबाहुः बलिं बद्ध्वा महीमिमाम् एवमुक्तस्तु सौहार्दात् लक्ष्मणेन स राघवः उवाच दीनया वाचा दुःखाभिहतचेतनः वनं सर्वं सुविचितं पद्मिन्यः फुल्लपङ्कजाः गिरिश्चायं महाप्राज्ञा बहुकन्दरनिर्झरः न हि पश्यामि वैदेहीं प्राणेभ्योऽपि गरीयसीम् एवं स विलपन् रामः सीताहरणकर्षितः दीनः शोकसमाविष्टः मुहूर्तं विह्वलोऽभवत् सन्तप्तो ह्यवसन्नाङ्गः गतबुद्धिर्विचेतनः निशसादातुरो दीनः निःश्वस्यासीतमायतम् बहुलं स तु निःश्वस्य रामो राजीवलोचनः हा प्रियेति विचुक्रोश बहुशो बाष्पगद्गदः तं ततः सान्त्वयामास लक्ष्मणः प्रियबान्धवः बहुप्रकारं धर्मज्ञः प्रसृतं प्रसृताञ्जलिः अनादृत्य तु तद्वाक्यं लक्ष्मणोऽष्टपुटाच्युतम् अपश्यंस्तां प्रियां सीतां प्राक्रोशत्स पुनः पुनः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 1षष्टितमः सर्गः।